திருச்சிற்றம்பலம். தென்னாடுடைய சிவனே போற்றி, எந்நாட்டார்க்கும் இறைவா போற்றி போற்றி. ஸ்ரீஹாலாஷ்ய மாஹாத்மியம் 6வது அத்தியாயம். ஐராவத சாப விமோச்சனம். षष्ठोऽध्यायः. सूतः इत्यगस्यात् समाकर्ण्य सर्वे तु मुनिपुङ्गवाः पुनश्च प्रार्थयामासुर कुम्भयोनिं तपोनिधिं। वयं सर्वे कृतार्थाः स्म श्रुत्वा पुण्यां कथामिमां। पुनस्तु किं किं देवेन कृतं कर्म महद्भुतं तत्सर्वं कथयास्माकं क्रमेण मुनिपुङ्गव। इति श्रुत्वा वचस्तेषां मुनीनां कुम्भसम्भवः। दुर्वाससो मुनिः शापात् मुक्तिनम् ऐरावतस्य च वसिष्ठादिमुनित्रेभ्यो वक्तुं समुपचक्रमे। अगस्त्यः पुरा निर्जित्य सङ्ग्रामे जम्भादीनसुरेश्वरान् महाविजयसम्पन्नो देवराजो मुधायुतः शैलराजेन शत्रुशम् उन्नत्या धवलद्विषा अत्यन्तधवलैर्दन्तैश्चतुर्भिश्च विराजितम् ऐरावतं समारुह्य गजराजं सुरेश्वरः त्रयस्त्रिंशत्कोटिसङ्ख्यैराम्रैश्चिद्दचारणैः गन्धर्वैः किन्नरैः अन्यैर्दिव्यैश्च मुनिपुङ्गवैः जयघोषं प्रकुर्वद्भिः तैः सर्वैः परितो वृतः पुरीं प्राप महानिन्द्रो महतीम् अमरावतीं। तथा दिवौकसः सर्वे सुवस्तूनि मुधा ददुः अनर्काणि उपहाराणि दिव्यानि विबुधोत्तमैः सर्पितानि जग्राह जम्भासुरनिषूदनः। दुर्वासास्तु महातेजाः काशीं सम्प्राप्य सादरम् सर्वतीर्थेषु संस्नाय सर्वलिङ्गानि पूज्य च नाम्ना कामेश्वरं लिङ्गं प्रतिष्ठाप्य प्रभुज्य च प्रदक्षिणनमस्कारस्तोत्रैः सम्पूज्य शङ्करम् सन्निधौ तस्य देवस्य लिङ्गमालोक्य संस्थितः तदा पतति लिङ्गस्य मस्तकस्थं महोत्पलम् गृहीत्वा तन्महाप्रीत्या स्वेच्छया सञ्चरन्मुनिः देवराजं तदा दृष्ट्वा शाशीर्भिरभिनन्द्य च प्रसादशङ्करस्येति ददौ तस्मै महोत्पलम् गृहीत्वा पाणिनैकेन तत्पुष्पं पागशासनः मोहितो जयलक्ष्म्या चरणधृत्वा निजमौलिना ऐरावतस्योत्तमाङ्गे स्थापयामास चोन्नते तन्मस्तकस्य चाञ्चल्या ततः पतति तत्तथा पतितं च स्वपादेन मर्दयित्वा पुनः पुनः क्रीडति अमरामातङ्गो मदयुक्तो विधेर्वशात् दुर्वासास्तु तदालोक्य कोपेन स्फुरिताधरः महेन्द्रं च गजेन्द्रं च शप्तुं प्राह समुद्यतः महेन्द्र त्वं गर्वतोऽसि दानवानां जयेन च समानमान्यैर्मुनिभिर्मामपि प्रविचार्य च न ददासि किरीटेन मया दत्तं महोत्पलम् अन्यैः समर्पितं सर्वं गृहीतं च त्वया धरात् किञ्चिञ्च मां न जानानि क्रुधा च तपसातुलं तस्माद्वन्मस्तकस्पायाद्य भेथा पाण्ड्यो भविष्यति ऐरावदक्षूत्रगज पृथिव्यां सञ्चरिष्यति इति दुर्वाससा शप्ते देवेन्द्रे सह वाहने उक्तवन्न क्षमस्वेति
प्रेणमुष्य पुनः पुनः सुरा सर्वे अनुश्रुत्यैनं प्रसन्नं चक्रिरे मुनिं जलस्योष्ण्यं शिखिस्पर्शान्न स्वभावस्तथा मुनेः कारणे सति रोषस्य प्रसन्नोदयया पव इति श्रुत्वा सुरवचो दुर्वासा च महामुनिः विहाय कोपं सहजमुवाचात सुरोत्तमान् मदुक्तमन्यथा कर्तुं न शक्तोऽहं दिवोकसः मच्चापमात्रसंयुक्तो न तु शक्रसवाहनः किं तु द्रोहेण शम्भोस्तु संयुक्तो महदाधुनाः वाराणसी महाक्षेत्रे मया संस्थापितस्य च कामेश्वराख्यलिङ्गस्य प्रसादस्तन्महोत्पलम् शक्रेण न धृतं मूर्ध्ना पदास्पृष्टं गजेन च औदासीन्यं लङ्घनं च प्रसादन्यमहोषिधुः सुमहत्पातकं प्रोक्तं शिवशास्त्रविशारदैः सुमहत्पातकानां तु प्रायश्चित्तं न विद्यते तथापि देवदेवेन रहस्येवं प्रभाषितं सुमहत्पातकानां तु प्रायश्चित्तमनोत्तमं तदहं कृपया वक्षे पापशापनिवृत्तये वेदानामस्तकैश्चैव प्रतिपादितमादरात् भूलोकशिवलोकाख्यं शिवक्षेत्रं महाद्भुतं महापापहरं चास्ति महाशापहरं च तत् हेमपद्माकरस्तत्र महातीर्थं च विद्यते श्रीहालाशेश्वरं लिङ्गम् अस्ति त्रैलोक्यविश्रुतं ये पापभीरवो लोके ये महाशापभीरवः ये वाञ्छन्ति महाभोगान् मुक्तिं वात्यन्तदुर्लभां ते सर्वे तत्र सम्प्राप्य भक्त्या च श्रद्धया सह महतीर्थे च संस्नाय दृष्ट्वा हालास्य नायकं सर्वदोषविनिर्मुक्ताः सर्वान् कामान् प्रयान्ति हि गजेन्द्रोऽपि महेन्द्रोऽपि प्राप्य हालास्यमुत्तमम् मम शापात् निर्मुक्तो भवेतां तावुभौ ध्रुवम् कृपया देवदेवस्य श्रीहालाशेश्वरस्य च किरीटमात्रमिन्द्रस्य पाण्ड्यभूपो भिनत्विति वत्सराणां शतं तावत् चरित्वा पृथिवीतले ऐरावतोऽपि तं नत्वा मुक्तो भवतु शापतः इत्युक्त्वा शिरसा धृत्वा गृहीत्वा तन्महोत्पलम् स्वच्छन्दगत्या संयुक्त प्रययौ स महामुनिः ऐरावतो मुनिः शापात् अतिनीलवपुर्धरः भुवि क्षूत्रगजो भूत्वा दण्डत्वय समन्वितः वनेषु हस्तिभिः सार्धं चचारतीव दुःखितः अनुभूय चिरं कालं दुःखं च मुनिशापचं श्रीहालास्यं शिवक्षेत्रं दैवकथया प्रविश्य च मुनिनोक्तं शापशान्त्यै स्मृत्वोपायं महत्तरं महातीर्थे महाभक्त्या करोति स्नानमुत्तमं स्नानमात्रेण शापोत्तं सद्यो नश्यति कल्मषम् चतुष्टयं च दन्तानां लब्ध्वा स्वस्य सितप्रभां प्रीत्या महत्या संयुक्तः सम्प्राप्य शिवसन्निधिं स्वकीयवर्गस्कन्दस्थविमानान्तरसुस्थितं शिवलिङ्गं समालोक्य सर्वैर्देवैः प्रपूजितं पुष्करेण गृहीतेन तीर्थोदयेनाभिषिच्य च उपचारेश गन्धात्यैर्मनसाराध्य पञ्चभिः स्तुत्वा नानाविधैः स्तोत्रैः सुन्दरेशं प्रणम्य च उत्थाय लिङ्गमालोक्य हालास्येष मयाचत मद्वंश्या भागते येन त्वदायातनधारकाः सुखम् अष्टन्त्यहमपि द्वधायतनधारकः
वसेयेमिति बुद्धिर्मे प्रसादः क्रियतां शिव। तद्वचः शङ्कर श्रुत्वा प्रागसान्निध्यकृद्गजम्। शङ्करः महाभक्तो महेन्द्रो मे तदीयस्त्वं च तत्समः। तं धारय तथैव त्वं तथैवाद्य मम प्रियम्। इत्युक्तो देवदेवेन गजेन्द्रः पुनरब्रवीत्। भगवन् पार्वतीनाथ भक्तवत्सल शङ्कर दुर्वाससो मुनिः शापम् अनुभूय महावने। पुनस्त्वहं त्वामभ्येत्य शिवमुक्तोऽस्मि शापतः। गजेन्द्रेषु यथा शम्भो श्रीमत्प्रसादधारिषु अनुग्रहस्त्वया कार्यो मय्यपि त्वं तथा कुरु। इत्युक्तो गजराजेन शम्भुप्राह गजेश्वरम्। तथास्तु गज गच्छ त्वम् इत्युक्त्वान्तर्तदेहरः। सर्वपापप्रशमनं सर्वशापहरं परं भूलोकशिवलोकाख्यं शिवक्षेत्रं पुरातनं। त्यक्त्वा गन्तुमनिच्छन् सन् देवपश्चिमभागतः। कात्वा तीर्थं स्वपादेन तत्तीरे तु घनातिपम्। शिवलिङ्गं च संस्थाप्य स्वनाम्ना सादरेण तु विनायकं च तल्लिङ्गं प्रपूज्य प्रतिवासरं। यथा तिष्ठति नागे च सन्तोषेण गजेश्वरः। भूलोकशिवलोके तु तथा तिष्ठति वैचिरम्। ऐरावतं मुक्तशापं परिज्ञाय सुरेश्वरः दूतं सम्प्रेषयामास सम्प्राप्तुम् अमरावतीम्। देवेन्द्राज्ञापयात् सद्यो निर्गत्य मधुरापुरात्। प्रस्थानं सुन्दरेशस्य पूर्वभागे विधाय च तत्रापि लिङ्गमतुलं कृत्वा स्वस्वामिनामतः। इन्द्रेश्वराख्यलिङ्गं च प्रतिष्ठाप्य प्रपूजयन्। नीपारण्यं मखक्षेत्रं न विहाय च सुस्थितः। पुनः प्रेक्षितधूतेन देवेन्द्रेण महागजः। त्रिदिवं च ययो सद्य स्वाम्यां नैव सङ्गयन्। कादितं गजपादेन तडाकं तीर्थमुत्तमं। गजपुष्करिणी चेति प्रतीतं नामधेयतः। विनायकोऽपि तीरस्थ ऐरावतविनायकः। ऐरावतेश्वरं लिङ्गं तत्प्रतिष्ठितमिष्टितम्। दृष्टमात्रेण हरति शापपापभयं महत्। गजपुष्करिणी तीर्थे स्नात्वा चैरावतेश्वरम्। दृष्ट्वा विमुच्यते पापैः शापैः सर्वामयैरपि। प्रस्थानं च यया विद्या करोत्यैरावतो गजः। नाम्ना प्रसिद्धा सावीति गजतावनस्वीतिका। प्रस्थितं यद्गजेन्द्रेण देवेन्द्रस्य महाज्ञया। नाम्ना चैरावतपुर् प्रसिद्धमधुनापि च। इन्द्रेश्वरं तत्र दृष्ट्वा पुरुषार्थमहानिधिम्। इन्द्रलोके वसेद्धीमान् यावन्द्रियाश्चतुर्दशः। एवमैरावतं शापान् मोचयित्वा महामुनेः अनुगृह्णाति देवेशो जीवन्मुक्तिपुरेश्वरः। इति द्वितीया लीला कृता हालाशवासिना। तां तु श्रुत्वा नरो धीमान् महापापैः प्रमोच्यते। इति श्रीस्कान्दे महापुराणे अगस्त्यसंहितायां हालास्यमाहात्म्ये ऐरावतशापविमोचनं नाम षष्ठोऽध्यायः। नमः पार्वतीपतये हर हर महादेवा। தென்னாடுடைய சிவனே போற்றி, எந்நாட்டார்க்கும் இறைவா போற்றி போற்றி. ஓம் நம சிவாய.